सर्वेभ्यः नमस्कारः। येनाक्षरसमां नाजमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै वाणिनजे नमः। येन भूता गिरसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं फलं तस्मै पाणिनजे नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रजम्. We'll first revise the third pada, Paniniya Sutra Pate, Tritiye Adhyaye, Triyah Pada. Those who would like to chant, kindly raise your hands. Sampurnam Bhagini. महोदय Sampurnam नमस्कार Bhagini. महोदय Namaskara. नमस्कार महोदय You can start. उणादयो सॉरी अथ पाणिनीयसूत्रपाठे तृतीयाध्याये तृतीयपादः उणादयो बहुलं भूते अपि दृश्यन्ते भविष्यति एकं यादयः यावत् पुराणि पादयोर्लट् विभाषा कदा खह्योर्हो ओहो किं वृद्धे लिप्सायां लिप्स्यमान सिद्धौ च लोटर्तल लक्षणे च लिङ् चोर्ध्व मौर्तिके Muhurtike. मूव महोदय मौहूर्तिके तुमुन्नव्लो क्रियायां क्रियार्तायां भाववचनां च अnkर्मणि च लृट् शेषे च लृटः सत्वा अग्रे गच्छत् उपरि अस्तु महोदय धन्यवादः महोदय अनद्यतने लुट् पदरुज विष पुरुषो घञ्ज सृस्तिरे भावे अकर्तरी च कारके संज्ञायां परिमाणाख्यायां सर्वेभ्यः इदं च धन्यवादः महोदय नमस्ते महोदय इगश्च उपसर्गेरुवः समियद्रुदुवः श्रेणीभुवोनुपसर्गे वौक्षुश्रुवः अवोदोर्नियः प्रेद्रुस्तुस्रुवः निरभ्योः पूल्वोः पुण्योर्ग्रह कृधान्ये यज्ञे समिस्तुवः प्रेस्त्रो यज्ञे प्रथने वावशब्दे छन्दो नाम्नि च उदिग्रह समिमुष्टौ परिण्यो नीणोर्द्यूताभ्रेषयोः परावनुपात्यय इणः विभयोः शेतेः पर्याये हस्तादाने चेरस्ते निवासचिति शरीरोपसमाधानेष्वादेश्चकः संघे चानौत्तराधर्ये कर्म व्यतिहारेण स्त्रियाम् अभिविधौ भाव इनुन् आक्रोशे वन्योर्ग्रहः प्रेलिप्सायां परौ यज्ञे नवृधान्ये उदिश्रयति यौति पूद्रुवः विभाषाङ्गिरुप्लुवोः धन्यवादः उमावधानी भगिनी राम राम विभाषाङ्गि रुप्लुवोः अवेग्रहो वर्षप्रतिबन्धे प्रे वणिजां रश्मौ च छादने परो भुवो वग्नाने एरच दोरप गृहवृधुरु निश्चिगमश्च उपसर्गेदः नौ न च व्यधजपोरनुपसर्गे स्वनः सोर्वा
यमः समुपनिविशेषु च नौ गदनदपठस्वनः क्वणो वीणायाञ्च नित्यं पणः परिमाणे मदोनुपसर्गे प्रमदसम्मदौ हर्षे समुदोरजः पशुषु अक्षेषु ग्लहः प्रजने सर्तेः ह्वः सम्प्रसारणञ्च न्यभ्यपविषु आङ्गि युद्धे एकं निपान भगिनि ह्वस्सम्प्रसारणं च न्यप्युपविषु ह्वः सम्प्रसारणं च न्यभ्युपविषु आङ्गि युद्धे निपानमाहावः भावेनुपसर्गस्य हनश्च वधः मूर्तौ घनः अन्तर्घनो देशे अगारैकदेशे प्रघणः प्रघाणश्च उद्घनोत्याधानम् अपघनोऽङ्गं करणे धन्यवाद उमामेश्वर नमस्कार महोदय नमस्कार परोघ कुत्राचा पडणे एकाशीतितः अपघनोऽङ्गम् ओम श्री गुरुभ्यो नमः अपघनोऽङ्गं कर्णेयो विदृशो त्वम्बेकच परोघः उपघ्न आश्रये सिद्धोघौ सिगोधौ तङ्घोद्धौ संगोधौ क्षम्यताम् संगोधौ गणप्रशंसयोः निगो निमितं यजयाच यदविच्छ प्रच्चरक्षोणं श्लपोनन् उपसर्गे घोक्तिः कर्मण्यधिकरणे च स्त्रियाङ्किन सागापापतो भावे मन्त्रे वृषेश पचमनविदभूवीरा उदात्तः उपरि कुर्यात् महोदय मन्त्रे वृषेश भूवीरा उदात्तः ऊतयूति ज्योतिषातिहेति कीर्तयच्च व्रजयजोर्भावेख्यप संज्ञायां समजनिषदनिपतम नवि दशुसिंह्यिनः सिंहस्य च इच्छा अप्रचयात् पुनः उपरि करोतु अलम् महोदय तावदेव शतमेव पाठितं धन्यवादः सुब्बलक्ष्मी नमस्कारः आचार्य अतः पाणिनीयसूत्रपाठे तृतीयाध्याये पुनः वदतु भगिनि अतः पाणिनीयसूत्रपाठे तृतीयाध्याये don't give the doubling effect atha paniniya you are telling atha paniniya atha and that sound is अवगतं महोदय अथ पाणिनीयसूत्रपाठे तृतीयाध्याये तृतीयः पादः उणादयो बहुलं भूतेऽपि दृश्यन्ते भविष्यति गम्यादयः यावत् पुरानिपातयोर्लट् विभाषा कदाकर्ह्योः किं वृत्ते लिप्सायां लिप्स्यमानसिद्धौ च लोडर्थलक्षणी च लिङ्चोर्ध्वमौहूर्तिके तुमुन्वुलौ क्रियायां क्रियार्थायां भाववचनाश्च अण्कर्मणि च लृट्शेषे च लृटः सद्वा अनद्यतने लुट् पदरुजविषस्पृशो घञ् सृस्थिरे भावे अकर्तरि चकारके संज्ञायां परिमाणासंख्यायां सर्वेभ्यः परिमाणाख्यायां there is no sankhya
क्षम्यतां परिमाणाख्यायां सर्वेभ्यः इङ्गश्च उपसर्गेरुवः समीयुद्रुवः धन्यवादः महोदय इङश्च उपसर्गेरुवः समियुद्रुवः श्रीनिभुवोनुपसर्गे वौक्षुश्रुवः अवोदोर्नियः प्रेदृस्रुवः निरभ्योः पूल्वोः उन्योर्ग्रहः कृधान्ये यज्ञे समिस्तुवः प्रेस्त्रो यज्ञे प्रथने वावशब्दे छन्दोनां निच उदिग्रहः समिमुष्टौ परिन्योर्नीनोर्द्यूताभ्रेशयोः परावनुपात्यय इणः विपयोष्येते पर्याये विपयोष्येते पर्याये हस्तादाने चेरस्तेये निवासचितिशरीरोपसमा धानेष्वदेशश्चकः समाधानेष्वादेश्चकः निवासचितिशरीरोपसमाधानेष्वादेश्चकः संघे च नमस्कारः महोदय नमस्कारः मम एकः सन्देहः प्रथमं पृच्छामि अत्र नम्बर् नुल् इति नकारः आगतम् दश तुमुन् तत्र उच्चारणे कथं नकारः भवति अग्रे अग्रे भवति इति कारणात् तुमुन् उळौ इति वक्तव्यं वा तुमुन् उळौ इत्युक्ते अस्माकं जिह्वा तस्य स्थानं परिवर्तयते तुमुन् उळौ क्रियायां तुमुन् नकारस्य उच्चारणे जिह्वा दन्तं स्पृशति ततः न इति कथने तत्र जिह्वायाः मध्यभागः वा जिह्वायाः तत्र अधोभागः वा मूर्धस्थानं स्पृशति तुमुन् उळौ you have to roll after telling tumun either roll your tongue such that you're below the base of the tongue that touches the hard palate or the soft palate. तुमुन् उळौ क्रियायां क्रियातायां शब्दभेदं शृणोति वा यदा अहम् उच्चारयामि इदानीं सम्यक् उक्तं तुमुन् उळौ क्रियायां क्रियार्थायाम् अस्तु तदेव मम सन्देहः आसीत् धन्यवादः महोदय इदानीं निवासचिति ततः आरम्भं करोमि निवासचिति शरीरोपसमाधानेष्वादेश्चकः संघे च नौत्तराधर्ये कर्म व्यतिहारेण स्त्रियाम् अभिविधौ भाव इन् आक्रोशे वन्योर्ग्रहः प्रेलिप्सायां परौ यज्ञे नौ वृधान्ये उदिश्रयति यौति पूद्रुवः विभाषानिरुक्लुवोः अवेग्रहो वर्षप्रतिबन्धे प्रेवनिजा रश्मौ च वृणोते राच्छादने
परौ भुवो विज्ञाने एरच ऋदोरप ग्रहवृद्र निश्चिगमश्च ग्रहवृद् निश्चिगमश्च उपसर्गेदः नौ नौ न च व्यधजपोरनुपसर्गे अलम् धन्यवादः। लङ्कासुरगमने your volume is too low, Bhagini. Can you speak closer to the mic or increase the mic volume? यथजपोरनुपसर्गे स्वनः सोर्वा यमः समुप निविषु च नौ गदनदपठ स्वनः क्वणो क्वणो वेणायां च नित्यं पणः परिमाणे मदोनुपसर्गे प्रसरसम्मदौ हर्षे भविष्यति वचने वरस्मिन् कालविभागे चानहोरात्राणां परिस्मिन् विभाषा लिङ्गनिमित्ते लृङ् क्रियातिपत्तौ भूते च भगिनी एकं क्षणं कुत्र अस्ति भवती? लिङ्गनिमित्ते लृङ् क्रियातिपत्तौ वा? तत् कथम् आगतम्? समुदोरजपशुषु अक्षेषु ग्लहः रजने सक्तेः वा सम्प्रसारणं च न्यभ्युपविषु आङ्गियुद्धे निपानामाहावः भावेनोपसर्गस्य हनुश्च वतः मूर्तौ घनः अन्तर्घनो देशे आगरैकदेशे प्रघणः प्रघाणश्च उद्घनोत्स्याघानम् आधानम् उद्घ्यनोत्माधानम् अपघनोङ्गम् अलम् धन्यवादाः। लाली भगिनी नमस्ते। नमस्कारः। अपघनोङ्गं करणेयस्विदृशु स्तम्भेकच परौखः उबङ्घ्र आश्रये सङ्गोधौ गणप्रशंसयोः निखो निमितं द्विदः त्रिः द्वितोध्वज एकं क्षणं भगिनी अत्र द्वितः त्रिः 88 द्विधत्रिः द्विधोध्वज यजयाज यद विच्छप्रच्छरक्षो नङ स्वपोनन उपसर्गे खोकिः कर्मण्यधिकरणे च स्त्रियां ज्ञ स्थागापापयो भावे स्थागापापचो भावे मन्द्रे वृष इषपजमन विद भूवीरा उदात्तः ऊदि यूदि जूदि सादि हेदि कीर्तयश्च व्रजयजो भावे क्यप
संज्ञायां समजनिषद निपद मनविद शुञ्चीं कृञिणः कृञशज इच्छा अप्रत्ययात् गुरोश्च हलः. Please move up. अलं भगिनी अलं धन्यवादः समयोक्तम् इतोपि अभ्यासः किञ्चित् करणीयः जानकीराजः भगिनी नमस्ते महोदय चतुरोत्तर एकशतात् आरभ्य वा नो प्रथमतः रैट् अत पाणिनीयाष्टाध्याये तृतीयाध्याये तृतीयः पादः उणादयो बहुलं भूतेऽपि दृश्यते. जानकीराजः भगिनी पाणिनीय सूत्रपाठे इति वक्तुं शक्यते अथवा पाणिनीयाष्टाध्याय्याम् अष्टाध्याय्याम् इति वक्तव्यम् अष्टाध्याये इति नास्ति अस्ति ओके महोदय पुनरेकवारं वदामि अत सूत्रपाठे तृतीयाध्याये तृतीयः पादः उणादयो बहुलं भूतेऽपि दृश्यन्ते भविष्यति गम्यादयः यावत् पुरा निपातयोर्लट् विभाषा कदा कर्ह्योः किं वृत्ते लिप्सायां लिप्स्यमानसिद्धौ च लोडर्थलक्षणे च लिङ्चोर्ध्वमौहूर्तिके तुमुन्वलौ क्रियार्थायां भाववचनाश्च अङ्कर्मणि च लृटशेषे च लृटः सद्वा अनद्यतने लुट् पदरुजविषस्पृशो गै सृस्थिरे भावे अकर्तरी च कारके संज्ञायां परिमाणाख्यायां सर्वेभ्यः इङश्च. धन्यवादः सम्यक्तम्. Anyone else would like to chant? Kindly raise your hand. नमस्कारः महोदय अहं प्रयत्नं करोमि वा शान्ति अवश्यं स्क्रीन् उपसर्गे इङश्च उपसर्गेरुवः समीयुद्धृदुवः श्रीणीभुवोनुपसर्गे वौ शुश्रुवः अवोदोर्नियः प्रे दृस्तुश्रुवः निरभ्यो पूल्वोः उन्योर्ग्रहः ग्रह ग्रह it is not grahah okay ग्रह उन्योर्ग्रह क्रूधान्ये यज्ञे समिस्तुवः प्रेस्त्रो यज्ञे प्रथने वाव शब्दे छन्दो नाम्नि च उदिग्रह समिमुष्टौ परिण्योर्नीनोर्द्युता प्रेषयोः परावनुपात्यय इनः व्युपयोषेते पर्याये हस्तादाने चेरस्तेये निवासचिति शरीरोपसमाधानेष्वादेशकः संगे चान. धन्यवादः. श्यामला नमस्ते महोदय. नमस्कारः. संगे जानोत्तर धैर्ये संघे जानोत्तरा धैर्ये संघे जानोत्तरा धैर्ये कर्म व्यतिहारेण
न कर्म च स्त्रियाम् अभिविधौ भाव इनुन् आक्रोश वन्योग्रहः प्रेलिप्सायां परौ यज्ञे नौवृधान्ये उदिश्रयति यौति पूद्रुवः उदिश्रयति यौ श्रौति पूद्रुवः विभाषाङ्गि लुप्लुवोः अवेग्रहो प्रतिबन्धे वे प्रेवणिजां रश्मौ च वृणोतेराच्छादने परौ भुवो वज्ञाने एरच रुदोरप ग्रहवदनि तत्र ऋदोरप् ऋदोरप ग्रहवृदिनि निश्चिगमश्च उपसर्गेदः नौण च धन्यवादः महोदय। धन्यवादः। अनुराधा भगिनी। नमस्कार आचार्य। फ्रॉम 61 onwards. आमां व्यधजोरनुपसर्गे स्वनः सोर्वा यमः समुपनिविशु च नौ गदनद पठस्वनः क्वणो वीणायाञ्च नित्यं पणः परिमाणे मदोनुपसर्गे प्रमाद सम्मदौ हर्षे समुदोरजः पशुषु अक्षेषु ग्लः प्रजने सर्तेः वः संप्रसारणञ्च न्यभ्युपविशु आंगी युद्धे निपानमाहावः भावेनुपसर्गस्य हनश्च वदः मूर्तौ घनः अंतर्घनो देशे अगारैकदेशे प्रगणः प्रघाणश्च उद्धनोत्याधानम्। नमस्ते आचार्य। नमस्कार। अपघनोऽङ्गं करणेयो विदृशो स्तम्भे कच परौघः उपघ्न आश्रये संगोद्घौ गणप्रशंसयोः निघो निमित्तं वितक्त्रीः वितोऽथु च यजया च यत विच्च प्रच्छ रक्षो नं स्वपोनन् उपसर्गे घोकिः कर्मण्यधिकरणे च स्त्रियाङ्क्तिन् स्थागापापचो भावे मंत्रे विशेष पचमनविद वीरा उदात्तः ऊति जूति साति हेति कीर्तयश्च व्रजयजोर्भावेक्यप संज्ञायां समजनिषद निपतमनविद शुंशिन्घ्निणः कृञश्च च इच्छा कृञश्च च। अस्तु धन्यवादः। We will do the Patha now. Then again, if time permits, we will ask for others. So others who have not chanted and would like to chant, you can chant later if time permits, or the tomorrow's class we will have the practice. Atha
पाणिनीयसूत्रपाठे तृतीयाध्याये तृतीयः पादः अथ पाणिनीयसूत्रपाठे तृतीयाध्याये तृतीयः पादः अथ पाणिनीयसूत्रपाठे तृतीयाध्याये तृतीयः पादः उणादयो बहुलम् उणादयो बहुलम् भूतेऽपि दृश्यन्ते भूतेऽपि दृश्यन्ते भविष्यति गम्यादयः यावत् पुरा निपातयोर्लट् विभाषा कदा कर्ह्योः किं वृत्ते लिप्सायां लिप्स्यमानसिद्धौ च लोडर्थलक्षणे च लिङ्चोर्ध्वमुहूर्तिके तुमुन्वलौ क्रियायां क्रियार्थायां भाववचनाश्च अण्कर्मणि च लृट्शेषे च लृटः सत्वा अनद्यतने लुट् पदरुजविषस्पृशोघं सृस्थिरे भावे अकर्तरिचकारके संज्ञायाम् परिमाणाख्यायां सर्वेभ्यः इङश्च उपसर्गेरुवः समियुद्रुदुवः ऋणीभुवोनुपसर्गे वौक्षश्रुवः अवोदोर्नियः प्रेतृस्तुस्रुवः निरभ्योः पूल्वोः उन्योर्ग्रः कृधान्ये यज्ञे समिस्तुवः प्रेस्त्रो यज्ञे
प्रथने वावशब्दे प्रथने वावशब्दे प्रथने वावशब्दे छन्दो नाम्नि च छन्दो नाम्नि च उदिग्रहः उदिग्रहः समिमुष्टौ समिमुष्टौ परिण्योर्नीणोर्द्यूताभ्रेषयोः परिण्योर्नीणोर्द्यूताभ्रेषयोः परावनुपात्यय इणः परावनुपात्यय इणः द्युपयोष्येतेः पर्याये हस्तादाने चेरस्तेजे हस्तादाने चेरस्तेये निवासचितिशरीरोपसमाधानेष्वादेश्चकः निवासचिति शरीरोपसमाधानेष्वादेश्चकः सङ्घे चानौत्तराधत्ये सङ्घे चानौत्तराधर्ये कर्मव्यतिहारेण स्त्रियाम् कर्मव्यतिहारेण स्त्रियाम् अभिविधौ भाव इनुन् अभिविधौ भाव इनुन् आक्रोशे वन्योर्ग्रहः आक्रोशे वन्योर्ग्रहः प्रेलिप्सायाम् परौ यज्ञे नौवृधान्ये उदिश्रयति यौति पूद्रुवः विभाषाङिरुप्लुवोः अवेग्रहो वर्षप्रतिबन्धे प्रेवणिजाम् रश्मौ च वृणोतेराच्छादने परौ भुवो वज्ञाने एरच हृदोरप ग्रहवृद्धि निश्चिगमश्च उपसर्गेदः नौण च व्यथजपोरनुपसर्गे स्वनः सोर्वा यमः समुपनिविशु च नौगदनदपठस्वनः
क्वणो वीणायाञ्च क्वणो वीणायाञ्च क्वणो वीणायाञ्च नित्यं पणः परिमाणे नित्यं पणः परिमाणे नित्यं पणः परिमाणे मदोनुपसर्गे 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 प्रमदसम्मदौ हर्षे प्रमदसम्मदौ हर्षे प्रमदसम्मदौ हर्षे समुदो रजः पशुषु समुदो रजः पशुषु समुदो रजः पशुषु अक्षे शुक्लः अक्षे शुक्लः अक्षे शुक्लः प्रजने सर्तेः रजने सर्तेः रजने सर्तेः क्वः सम्प्रसारणं चन्यभ्युपविशु क्वः सम्प्रसारणं चन्यभ्युपविशु क्वः सम्प्रसारणं चन्यभ्युपविशु सम्यक् शृणोतु क्वः सम्प्रसारणं चन्यभ्युपविशु क्वः सम्प्रसारणं चन्यभ्युपविशु क्वः सम्प्रसारणं चन्यभ्युपविशु आङ्युक्थे आङ्युद्धे आङ्युद्धे निपानमाहावः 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 भावेनुपसर्गस्य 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 हनश्च वधः हनश्च वधः हनश्च वधः मूर्तौ घनः मूर्तौ घनः मूर्तौ घनः अन्तर्घनो देशे अन्तर्घनो देशे अन्तर्घनो देशे अकारैकदेशे प्रघणः प्रघाणश्च अगारैकदेशे प्रघणः प्रघाणश्च अगारैकदेशे प्रघणः प्रघाणश्च उद्घनोत्याधानम् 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 अपघनोऽङ्गम् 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 करणेयो विद्रुषु करणेयो विदृशु करणेयो विदृशु स्तम्भे कच स्तम्भे कच स्तम्भे कच परौघः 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 उपघ्न आश्रजे उपघ्न आश्रये उपघ्न आश्रये सङ्घोद्घौ गणप्रशंसयोः सङ्घोद्गौ गणप्रशंसयोः सङ्घोद्गौ गणप्रशंसयोः निघोनिमितम् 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 द्वितः त्रिः द्वितः त्रिः द्वितः त्रिः द्वितोऽथुच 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 यजयाचयत विच्छप्रच्छरक्षोणम् यजयाचयत विच्छप्रच्छरक्षोणम् यजयाचयत विच्छप्रच्छरक्षोणम् स्वपोनन् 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 उपसर्गे घोः किः उपसर्गे घोः किः उपसर्गे घोः किः कर्मण्यधिकरणे च कर्मण्यधिकरणे च कर्मण्यधिकरणे च क्रियाङ्क्तिन् स्त्रियाङ्क्तिन् स्त्रियाङ्क्तिन् स्थागापापचो भावे स्थागापापचो भावे स्थागापापचो भावे मन्त्रे वृषेशपचमनविदभूवीरा उदात्तः
मंत्रे वृषशपचमनविद भूवीर उदात्तः मंत्रे वृषशपचमनविद भूवीर उदात्तः ऊति यूति जूति साति ऊति यूति जूति साति हेति कीर्तयश्च ऊति यूति जूति साति हेति कीर्तयश्च ऊति यूति जूति साति हेति कीर्तयश्च प्रजयजोर्भावेक्यप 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 संज्ञायां समजनिषदनिपतमनविदशुंषीङ्घ्रिणः संज्ञायां समजनिषदनिपतमनविदशुंषीङ्घ्रिणः संज्ञायां समजनिषदनिपतमनविदशुंषीङ्घ्रिणः कृञश्च च क्रियश्च च क्रियश्च च इच्छा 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 anyone would like to chant? Sheetal with me. महोदय उणादयो बहुलं भूतेऽपि दृश्यन्ते भविष्यति गम्यादयः यावत् पुरा निपातयोर्लट् विभाषा कदा कर्ह्योः सम्यक् वा विभाषा कदा किं वृत्ते लिप्तायां लिप्स्यमानसिद्धौ च लोडर्थलक्षणे च लिङ् चोर्ध्वमौहूर्तिके तुमुन्मृणुलौ क्रियायां क्रियार्थायां भाववचनाश्च अणकर्मणि च रुट् शेषे च रुटः सद्वा अनद्यतने लुट् पदरुज विषस्पृशो घञ श्रुस्थिरे भावे अकर्तरि च कारके संज्ञायां परिमाणाख्यायां सर्वेभ्यः इडश्च इंगश्च महोदय मम एक प्रश्न अस्ति हम प्रैक्टिस करते हैं तो ये पूरा वर्ड नहीं आता है तो ये जो आप जो पीडीएफ शेयर करते हैं ना तो वो कहाँ वो पीडीएफ कहाँ मिलेगी अष्टाध्यायी में तो ये पीडीएफ नहीं है अष्टाध्यायी इस कोर्स में हम पीडीएफ अपलोड नहीं कर रहे हैं मतलब पीडीएफ ही उपयोग नहीं कर रहे हैं तो आपको ये चाहिए तो ये फ्री वेबसाइट है अष्टाध्यायी.com ये वेबसाइट लिंक आपको दिख रहा है क्या ये तो लिंक वहाँ पे तो नहीं है मैं यूज करती हूँ वो तो हाँ उसमें अष्टाध्यायी.com अगर आप जाएंगे तो सूत्र ऐसा एक स्क्रीन आएगा हाँ इधर मोर में जाइए मोर में दक्षिण भाग में आपको ये साधनानि कर जो शीर्षिका है उसके नीचे अष्टाध्यायी पारायणम ये पारायणम अष्टाध्यायी पारायणम पारायण के लिए उपयुक्त ये अंतर्जाल का एक पुट आपको मिलेगा तो ये क्लिक करेंगे तो ये आएगा इधर आप सिलेक्ट कर सकते हैं किस अध्याय का किस पाद आप पारायण करना चाहते हैं उस पर आप क्लिक करेंगे तो उस अध्याय का उस पाद उद्घाटित होगा तो ऐसे या फिर आपका और एक उपाय है ये लिंक में अष्टाध्यायी.com डालने के बाद /chanting
हाँ वो तो है। हाँ ये डालेंगे ये डालेंगे तो भी आपको वही अंतर्जाल मिलेगा। मिलता है वो, देखती हूँ चलो। आप अभी ट्राई कर सकते हैं, हाँ मैं वो उधर ही कोशिश हूँ। कर बाद में आप बताइए। आपको यदि कोई मुश्किल हाँ होगा तो क्या आप आ रहा। बता सकते हाँ ठीक है, ठीक, धन्यवाद महोदय। हैं। ठीक है। हाँ मिल गया हाँ, सर, ठीक है, हाँ। तो इधर ही आपको ऑडियो भी मिलेगा, इधर ही सब कुछ मिल जाएगा। हाँ हाँ मिला मिला दीदी, तो धन्यवाद महोदय। धन्यवाद। आने में Namaste. I was very busy at work. I could not practice. हाँ Uh, उपसर्गेरुवः समियुद्धृदुवः श्रीणीभुवोनुपसर्गे वौक्षुश्रुवः अवोदोर्नियः प्रेदृस्रुवः निरम्भ्योऽप्लुवोः उन्योर्ग्रह कृधान्ये यज्ञे समिस्तुवः प्रेस्रोयज्ञे प्रथने वावशब्दे धन्दो नाम्नि च उदिग्रहः समीमुष्टौ परिण्योर्नीर्नोर्द्युताभ्रेषयोः परावनुपात्यय इनः व्युपयोष्येतेः पर्याये हस्तादाने चरस्ते ये चेरस्ते हस्तादाने चेरस्ते ये अलमलं धन्यवादः। धन्यवादः। अलम् सम्यक् उक्तं। नेक्स्ट् रामकृष्णमहोदय। नमस्काराः। नमस्कारः। हस्तादाने चेरस्ते ये निवासचितिशरीरोपसमाधानेष्वादेश्च कः संघे चानौत्तराधर्ये कर्मव्यतिहारेण च स्त्रियाम् अभिविद्यौ भाव इनुन् आक्रोशेवन्योर्ग्रहः प्रेलिप्सायाम् परौ यज्ञे नौ वृधान्ये उदिश्रयते यौति पूर्द्रुवः विभाषाङ्गिरुप्लुवोः अवेग्रहो वर्षप्रतिबन्धे प्रेमणिजां रश्मौ च वृणौ तेराच्छादने परौ भुवो वज्ञाने एरचि रूदोरपु ग्रहवृदृनिश्चिगमश्च उपसर्गेदः नौण च व्यधजपोरनुपसर्गे। अलं महोदय, अलं धन्यवादः। नमस्कारः। नेक्स्ट सुजाता भगिनी। नमस्ते महोदय। नमस्कारः। व्यधजपोरनुपसर्गे स्वनहसोर्वा यमः समुपवनिविषु च नौगदनदपटस्वनः पणो वीणायाञ्च नित्यं पणः परिमाणे मदोनुपसर्गे प्रमदसम्मदौ हर्षे समुदो रजः पशुषु अक्षे शुक्लः प्रजने सर्तेः सम्प्रसारणञ्च न्यभ्युपविशु आङियुद्धे निपानमाहावः भावेनुपसर्गस्य हनश्च वधः मूर्तौ घनः अन्तर्घनो देशे अगारकैकदेशे प्रगणः प्रगाणश्च उद्घनोत्याधानं
अपघनोऽङ्गं करणेयो. अलं भगिनि, अलमलं. धन्यवादः. Anyone else would like to chant? आचार्य एका शङ्का अस्ति उद्घनो अस्ति वा उद्घनो अस्ति उद्घनो द अधिक ध अस्ति वा घ अस्ति कवर्गस्य धकार. आमाम् अस्तु धन्यवादः मम मम अपि प्रश्नः अस्ति 86 संगोद उद्गौ she is asking only that, right? उद्घनोत्याधान उद्घनोत्याधान धनो घ घ ख ख ग घ उद्घनो संगोद घौ संघोद घौ. There also it is the same, but you know, I think she Anuradha Bhagini asked Upaghanongam, the 80th sutra, right? Anuradha Bhagini. हाँ आमाम् अत्र घ अस्ति वा ध अस्ति इति मम प्रश्न. घकारः घकारः जनरली इट इज ऑलवेज दकार धकार अस्ति अत्र घकार अस्ति. आमाम्. What is the problem is 80 and 86 both are udgau. Both are correct. Correct. Sanghodghau udghanongam. Sorry, udghanotyadhan. Okay. अत्र 86 इत्यत्र दकारोत्तरवर्ती धकार अस्ति अत्र. नैव धकारः संघ उद्घ उद्घः इत्येव शब्दः. संघोद्घौ गणप्रशंसयोः. अस्तु अस्तु तत् सम्यक् न दृश्यते. अस्मिन् फाण्ट् मध्ये, in this font there is a problem. That is, what is the difference? How is the difference is the is represented like this, but the is represented like this. So this is the subtle difference. When I write big, you will get to know, but here you will not get to know that difference. But actually, if this line is joining dakara, then that is dha. If you have a zero here, a circle here, then it is dha. So Yes, this yes, is the difference actually. But in this font, it is not clearly evident, especially when the font size is small. If you zoom it, you will get to know. Okay, okay. Now got it. That zero is making it is not seen, or it is not. We are not able to specify. Okay. Correct. 337 it is Mahoday. 337 it is the lipsyamana siddhau cha. Siddhau cha. Correct. So it is there. It is dha. Dakarasya dhakaraha. See, I will just 80 is both one. Mahoday, 80 is both one. Both, okay, that's the second one. No, there is only udgha. Udghanotyagdhanam. Da. That is dha is there, but along with dakara, it is dha. Okay. The example you told first, that lipsyamana siddhaucha. There it is dha. Siddhaucha. Here it is dha. Udghan, udgha. Udghanotyadha. So if you see, there's no, see here, there's no, that circle is not there. So this is udgha. And this line has touched the dakara. If you see this line, it has touched dakara. So that is udgha. So that is how this font is. Yeah, 337 is the siddhaucha. Yes. There it is lipsyamana siddhaucha. Excellent. So we'll end today's class with this. Sarve dhanyavadaha. Agrima kakshataha nutana paathaha prarapsyate. Dhanyavadaha. Yena aksharasamam najamathigam maheshwarat कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः.
राम